शुभमध्याह्नः। अधुना वयं सर्वे अभ्यासपत्रिकायाः सम्बन्धवाचकाः इति पाठं पठामः। सम्बन्ध अर्थः किमस्ति? रिलेशन्। अत्र पश्यन्तु, अहं पठामि। दशरथः कस्य पिता आसीत्? दशरथः रामस्य पिता आसीत्। रामस्य पिता कः आसीत्? दशरथः। दशरथस्य पुत्रः कः आसीत्? रामः। दशरथस्य पुत्रः रामः। अस्य कस्य सम्बन्धार्थे अत्र षष्ठीविभक्त्याः प्रयोगः भवति। दशरथस्य पुत्रः रामः। रामस्य पिता दशरथः। रावणस्य पुत्रः मेघनादः। मेघनादस्य पिता रावणः। धृतराष्ट्रस्य पुत्रः दुर्योधनः। दुर्योधनस्य पिता धृतराष्ट्रः। रामस्य पुत्रः लवः। लवस्य पिता रामः। भीमस्य पुत्रः घटोत्कचः। घटोत्कचस्य पिता भीमः। सर्वे एतत् ज्ञातवन्तः वा? अत्र पश्यन्तु, अत्र भवतां कृते अत्र उदाहरणानि सन्ति, तथा रिक्तस्थानानि अपि भरन्तु। अनन्तरं पश्यामः। रामायणं, महाभारतं, रघुवंशं, गीतगोविन्दं। ग्रन्थाः ते ग्रन्थाः। वाल्मीकिः, व्यासः, जयदेवः कवयः। रामायणस्य कविः वाल्मीकिः। महाभारतस्य कविः व्यासः। रघुवंशस्य कविः कालिदासः। गीतागोविन्दस्य कविः जयदेवः। अत्र पश्यन्तु, अत्र उदाहरणानि सन्ति, तथा रिक्तस्थानानि अपि पूरयन्तु। भवन्तः सर्वे पुस्तिकायाम् अपि लिखन्तु। सीता, उर्मिला, रमा, पार्वती, रुक्मिणी। अधुना पश्यन्तु। पति पत्नी। रामः, लक्ष्मणः, शिवः, विठ्ठलः। अधुना सर्वे पश्यन्तु। सीता आकारान्त स्त्रीलिङ्ग, माला शब्दकृते। सीता, सीते, सीताः। सीतां, सीते, सीताः द्वितीया। सीतया, सीताभ्यां, सीताभिः तृतीया। सीतायै, सीताभ्यां, सीताभ्यः चतुर्थी। सीतायाः, सीताभ्यां, सीताभ्यः पञ्चमी। सीतायाः, सीतयोः, सीतायां षष्ठी। अत्र पश्यन्तु। सीता षष्ठीविभक्ति किम् आगच्छति? सीतायाः। सीतायाः पतिः रामः। उर्मिलायाः पतिः लक्ष्मणः। रमायाः पतिः माधवः। पार्वत्याः पतिः, पार्वती ईकारान्त स्त्रीलिङ्ग, नदी, नद्यौ, नद्यः। पार्वत्याः पतिः शिवः। पार्वत्याः पतिः शिवः।
रुक्मिण्याः पतिः विठ्ठलः। अत्र पश्यन्तु अधुना रामस्य पत्नी सीता, लक्ष्मणस्य पत्नी उर्मिला, माधवस्य पत्नी वदन्तु रमा, शिवस्य पत्नी पार्वती, विठ्ठलस्य पत्नी रुक्मिणी। अत्र पश्यन्तु, भवन्तः सर्वे रिक्तस्थानानि पूरयन्तु। अत्र पश्यन्तु, अत्र एकः छात्रः अस्ति, अत्र एका छात्रा अस्ति। द्वे अपि शालायाः तथा वस्तूनि वर्णनं कुरुतः। पश्यन्तु, एषः वदति एषा मम पाठशाला, एषा तव पाठशाला। अत्र द्वे पाठशाले स्तः। एषा मम पाठशाला, एषा तव पाठशाला। एषः मम स्यूतः, सः वदति एषः मम स्यूतः। एतस्य वर्णः नीलः, स्यूतः बैग्, वर्णः नीलः। अधुना सा छात्रा वदति एषा तव कुपी, एषा तव कुपी। एतस्याः वर्णः रक्तः, एतस्याः वर्णः रक्तः, रक्तः रेड् कलर्। अधुना अत्र पश्यन्तु, एकः छात्रः किं वदति, कस्मै प्रति अपि वदति, तस्य, तस्याः, तस्य पुल्लिङ्ग, कस्य, तस्य, तस्याः स्त्रीलिङ्ग, सः बालकः, तद् तस्य पुस्तकं, तस्य हस्ते किम् अस्ति, पुस्तकम् अस्ति, तद् तस्य पुस्तकं। कोऽपि अन्यः बालकः अत्र परिचयं कुर्वन्ति, करोति। पश्यतु, सः कः, सः बालकः, तद् तस्य पुस्तकं, पुस्तकस्य नाम आमोदः, सा तस्य लेखनी। पश्यन्तु, तस्य हस्ते लेखनी अस्ति, अन्यः बालकः वर्णयति, सा तस्य लेखनी। तस्याः वर्णः कृष्णः, कृष्णः ब्लाक्। अधुना अन्य कोऽपि महिलायाः वर्णनं कुर्वन्ति। पश्यतु, सा का, सा महिला, तस्याः शाटिका पीता, कलर् आफ् द सारी इस् येल्लो, तस्याः स्यूतः कृष्णः, कस्याः स्यूतः कृष्णः, तस्याः स्यूतः कृष्णः। अधुना तदनन्तरम् अत्र पश्यन्तु, कृति, छात्रः स्वसमीपे तथा च दूरे उपविष्टस्य छात्रस्य नाम कथयति। एतस्य नाम हरीशः, एतस्याः नाम रमा, तस्य नाम मकरन्दः, तस्याः नाम उमा। काकस्य वर्णः कृष्णः, पर्णस्य वर्णः हरितः, आम्रस्य वर्णः पीतः, गगनस्य वर्णः नीलः। अधुना भवन्तः कुर्वन्तु, शर्करा स्वादः मधुर, शर्करा आकारान्त स्त्रीलिङ्ग, शर्करायाः स्वादः मधुरः, यानस्य वेगः अधिकः, बालकस्य युतकं मलिनं, युतकं बैग्, नदी, नद्याः जलं शीतं। मेलनं कुरुत अधुना, एषः, एषः, तद्, अहं, त्वम्, एषा, मम, एतस्य, सूर्यः, एतस्याः, तव। अधुना मम सह करोतु, एषः एतस्य, तद् तस्य, अहं मम, त्वं तव, एषा एतस्याः,
अत्र एषः प्रथमा विभक्ति, एतस्य षष्ठी विभक्ति, तद् प्रथमा विभक्ति, तस्य षष्ठी विभक्ति, अहं प्रथमा विभक्ति, मम षष्ठी विभक्ति, त्वं प्रथमा विभक्ति, तव षष्ठी विभक्ति, एषा प्रथमा विभक्ति, एतस्याः षष्ठी विभक्ति। शब्दरूपाणि लिखन्तु तथा देव देवस्य, सूर्य सूर्यस्य, एतदेव प्रकारे भवन्तः सर्वे कुर्वन्तु। अधुना अत्र पश्यतु, चित्रस्य शब्दानाम् आधारेण वाक्यानि रचयत। यथा पाठशालायाः पुरतः ध्वजस्तम्भः अस्ति, पुरतः इन् फ्रण्ट् आफ्। अधुना वयं सर्वे वाक्यानि रचयामः। पाठशालायाः पृष्ठतः पर्वतः अस्ति, बेक्। पाठशालायाः उपरि मेघाः अस्ति, खगाः उड्डयन्ति, सूर्यः अस्ति। पाठशालायाः वामतः वृक्षः अस्ति। पाठशालायाः वामतः वामतः, पाठशालायाः दक्षिणतः उद्यानम् अस्ति। सर्वम् अधुना समाप्तं। भवन्तः सर्वे अनन्तरं पाठं लिखन्तु, पुस्तिकायामपि लिखन्तु। धन्यवादः।